अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। संसदः परिसरे बलात् मुष्टामुष्टिप्रकरणे राहुल गान्धेः वर्धिताः समस्याः। दिल्ल्यारक्षिबलेन राहुल गान्धेः विरुद्धं पञ्जीकृतं प्रकरणं विशेषान्वेषणाभिकरणं प्रति प्रेषितम्। प्रधानमंत्री नरेंद्र मोदी अद्य कुवैत देशं गच्छति। तत्र शीर्षनेतृत्वैः समं करिष्यति मन्त्रणाः। प्रायः 43 वर्षाणाम् अनन्तरं कोऽपि भारतीय प्रधानमन्त्री कुवैत देशस्य यात्रां करोति। जीएसटी इत्येतस्य वस्तुसेवाकरपरिषदः 55तमम् उपवेशनम् अद्य प्रभृति राजस्थान राज्यस्य जैसलमेर नगरे समारभते। गतदिने जैसलमेर स्थलं प्राप्तवती वित्तमन्त्रिपदासीना निर्मला सीतारमणः आगामिने केन्द्रीयार्थसङ्कल्पपत्रविषये परामर्शम् अपि कृतवती। गृहमन्त्री अमित शाहः अद्य अगरतला स्थले पूर्वोत्तरपरिषदः 270तमस्य पूर्णसत्रस्य कुर्यात् अध्यक्षतां। तावत् असौ बैंक प्रमुखैः समम् अपि कुर्यात् तत्र मन्त्रणाम्। अपि च अन्ते आन्तरिक शान्ति वैश्विक सद्भाव इति विषयमधिकृत्य जगति अद्य आचर्यमाणः अस्ति प्रथमः विश्वध्यानदिवसः। ध्यानस्य लाभविषये जागरूकता वर्धनमस्ति ध्यानदिवसायोजनस्य उद्देश्यम्। तावत् वार्ताः विस्तरेण। प्रधानमन्त्री नरेंद्र मोदी द्विदिवसीय यात्राम् उद्दिश्य अद्य कुवैत देशं गच्छति। प्रायः 43 वर्षाणाम् अनन्तरं कोऽपि भारतीयः प्रधानमन्त्री कुवैत देशस्य यात्रां करोति। ध्येयं यत् कुवैत देशस्य प्रमुखस्य अमीर शेख मिशाल अल अहमद अल जबर अल सबा इत्येतस्य निमन्त्रणं स्वीकृत्य प्रधानमन्त्रिणः एषा यात्रा जायमाना अस्ति। निजयात्रावधौ प्रधानमन्त्री नरेंद्र मोदी तत्र कुवैत देशस्य शीर्षनेतृत्वैः समं द्विपक्षीयाः वार्ताः करिष्यति। सममेव कुवैत देशे निवसतः भारतीयं समुदायमपि सम्बोधयिष्यति प्रधानमन्त्री। अत्र एतत् अवधेयं यत् भारत-कुवैत देशयोः मध्ये पारस्परिकरीत्या घनिष्ठः मैत्रीपूर्णाः सम्बन्धाः सन्ति। तावत् भारत-कुवैत इति देशद्वयोः गणना शीर्षव्यापारिकसहभागिदेशेषु अपि भवति। प्रधानमन्त्री नरेंद्र मोदी कुवैत देशं गच्छति। एतदालक्ष्य विदेशमन्त्रालयेन सूचितं यत् प्रधानमन्त्रिणः कुवैत देशस्य एषा यात्रा अतीव महत्त्वपूर्णा अस्ति। प्रधानमन्त्रिणः एतेन यात्रामाध्यमेन द्वयोः देशयोः मध्ये व्यापारिक रणनीतिकसहभागितायां नवः अध्यायः संयुक्तः भविष्यति। Honorable Prime Minister Sri Narendra Modi will undertake a visit to Kuwait on 21st and 22nd December 2024 at the invitation of the Amir of the State of Kuwait, His Highness Sheikh Mashal Al Ahmed Al Jabbar Al Sabah. This marks the first visit by an Indian Prime Minister to Kuwait in 43 years and therefore assumes considerable significance. India and Kuwait share an age-old bond characterized by historical ties, robust economic exchanges, and vibrant cultural connections. राष्ट्रपतिपदासीना द्रौपदी मुर्मुः गतदिने हैदराबाद नगरे स्थितेन कॉलेज ऑफ डिफेंस मैनेजमेंट इत्येतेन रक्षाप्रबन्धनमहाविद्यालयेन आयोजितं प्रेसिडेंट कलर्स इति राष्ट्रपतिध्वजसमारोहं सम्बोधितवती। समारोहे असौ एकां स्मारकप्रैषचिटिकां, विशिष्टमुखपृष्ठम् अथ स्मारकपदकमपि लोकार्पितवती। अत्र कार्यक्रमे प्रदेशस्य राज्यपालः जिष्णुदेवः वर्मा, रक्षाप्रमुखाध्यक्षः जनरल अनिल चौहानः, तेलंगानाराज्यस्य मन्त्री सीताक्काः अथ अनेके गणमान्याः जनाः समुपस्थिताः जाताः। कार्यक्रमं सम्बोधयति राष्ट्रपतिवर्या विशेषतया महिलाधिकारिणां प्रवर्धमानं प्रतिनिधित्वं वर्णितवती। अथ उक्तवती यत् प्रभाविनिर्णयस्य सक्षमरणनीतिनेतॄणां च विकासे एतेन संस्थानेन महद्योगदानं कृतमस्ति।
I am happy to see the women officers today. I have been encouraging and appreciating our women officers at various events of defense services for making a mark in different domains. You are an inspiration for all the other women and young girls who have dared to dream. तावत् राष्ट्रीय सुरक्षा स्थितिम् आलक्ष्य राष्ट्रपतिः सेनायां नवाचार प्रयोग पुरस्सरं सज्जतायाः आवश्यकतां सबलं प्रतिपादितवती। अत्रान्तरे राष्ट्रपतिः द्रौपदी मुर्मुः अंतरिक्ष रक्षा प्रौद्योगिकी सन्निभानाम् अत्याधुनिक प्रविधीनाम् अनुप्रयोग पुरस्सरं रक्षाक्षेत्रस्य आधुनिकीकरण प्रयासान् अपि रेखाङ्कितवती। The Government of India has taken several measures to enhance indigenous capabilities of defense industry. Through initiatives such as Make in India, ease of doing business and development of defense industrial corridors, the government is encouraging Indian and foreign investors to invest in our defense sectors. With emphasis on indigenization, many defense products have been identified for domestic manufacturing and will not be imported. एतदतिरिच्य राष्ट्रपतिपदासीना द्रौपदी मुर्मुः हैदराबादे स्थिते रक्षाप्रबन्धन महाविद्यालये आयोजिते राष्ट्रपतिध्वज समारोहे सशस्त्रबलानि आधुनिकयुद्धाय सज्जतायाः आह्वानमपि कृतवती। गृहमन्त्री अमितशाहः अद्य त्रिपुराराज्यस्य राजधान्याम् अगरतला इत्यत्र पूर्वोत्तरपरिषदः NEC इत्येतस्य सचिवालयस्य 270तमस्य पूर्णाधिवेशनस्य अध्यक्षतां कुर्यात्। एतस्मिन् कार्यक्रमे पूर्वोत्तरविकासमन्त्री ज्योतिरादित्य सिन्धियाः अथ पूर्वोत्तरक्षेत्रस्य समेषां राज्यानां राज्यपालाः, मुख्यमन्त्रिणः अथ वरिष्ठाः प्रशासनाधिकारिणः सहभागितां समाचरेयुः। एतदतिरिच्य गृहमन्त्री नॉर्थ ईस्ट बैंकर कॉन्क्लेव 2.0 इत्येतेन सम्मेलनेन सममेव नॉर्थ ईस्टर्न स्पेस एप्लिकेशन सेंटर इत्येतस्य 12 सम्मेलने अपि सहभागितां समाचरेत्। पश्चिमबंगालस्य सिलीगुड़ी स्थले गतदिने सशस्त्र सीमाबलस्य 61तमे स्थापनादिवसावसरे कार्यक्रमः आयोजितः गतः। अत्र कार्यक्रमे केन्द्रीयः गृहमन्त्री अमितशाहः सम्मिलितः अभवत्। कार्यक्रमं सम्बोधयन् असौ उक्तवान् यत् सशस्त्र सीमाबलेन सीमातः मादकद्रव्याणां प्रतिरोधनम्, अवैधप्रवेशम् अथ अवैधरीत्या शस्त्रास्त्राणाम् आदानप्रदानावरोधनम् उद्दिश्य महती सफलता प्राप्ता अस्ति। खुली सीमा से नारकोटिक्स, मानव तस्करी, हथियारों की आवाजाही और देश विरोधी तत्वों की घुसपैठ को बड़ी मुस्तैदी के साथ एसएसबी के जवानों ने रोका है। इतना ही नहीं, पूर्वी क्षेत्र में नक्सल विरोधी अभियान में केवल एसएसबी ने सीआरपीएफ और स्थानीय पुलिस बल को साथ में लेकर ये पूरे पूर्वी क्षेत्र को नक्सल से मुक्त करने में एक महत्वपूर्ण भूमिका निभाई है। भारत और नेपाल की मैत्री संधि की मर्यादा का हर हालत में सम्मान करते हुए नो मैंस लैंड में 1100 से ज्यादा अतिक्रमण को एसएसबी के द्वारा हटाया गया। ये मैं मानता हूं कि बहुत बड़ी उपलब्धि है। जीएसटी इत्येतस्य वस्तु सेवा कर परिषदः 55तमम् उपवेशनम् अद्य प्रभृति राजस्थानराज्यस्य जैसलमेर नगरे समारभते। एतस्मिन् उपवेशने सहभागितां समाचरितुं वित्तमन्त्रिपदासीना निर्मला सीतारमणः गतदिने जैसलमेर स्थलं प्राप्तवती अथ आगामिने केन्द्रीयार्थसङ्कल्पपत्र विषये परामर्शमपि कृतवती। अत्र उपवेशने राज्यानां वित्तमन्त्रिणः अथ सम्बद्धाः प्रमुखाः अधिकारिणः सम्मिलिताः भवन्ति। संसदः शीतकालीनं सत्रं गतदिने समाप्तं गतम्। शीतकालीनसत्रावधौ संसदि सञ्जातं कार्यजातम् अवलम्ब्य संसदीय कार्यमन्त्री किरेन रिजिजुः वार्ताहरसम्मेलने सूचितवान्। तावत् केन्द्रीयः मन्त्री विज्ञापितवान् यत् संसदः सत्रावधौ लोकसभायाः आहत्य 20 अथ राज्यसभायाः 19 मन्त्रणाः समाचरिताः। लोकसभायां तावत् 5 विधेयकानि उपस्थापितं गतानि, एतेषु 4 विधेयकानि पारितं गतानि। तत्रैव राज्यसभायां विधेयकचतुष्टयं समुपस्थापितं गतम्।
विदेशवार्तायां तावत् संयुक्तराज्यामेरिकीयेन प्रतिनिधिसभया शटडाउन इति पिधानस्य अग्रे सारणपरं विधेयकम् अभ्युपगतम्। तावत् एतद् विधेयकम् अधिकृत्य अग्रिमकार्याचरणार्थम् एतत् सीनेट् इति सम्बद्धासन्दं प्रति प्रेषितम्। अद्य अधिविश्वं विश्वध्यानदिवसः आचर्यमाणः अस्ति। संयुक्तराष्ट्रेण तावत् डिसेम्बर् मासस्य 21 दिनाङ्के विश्वध्यानदिवसत्वेन घोषितः अस्ति। तावत् प्रथमे विश्वध्यानदिवसावसरे अद्य संयुक्तराष्ट्रमुख्यालये वैश्विकध्यानसत्रस्य सजीवं प्रसारणं भवेत्। एतस्य कार्यक्रमस्य नेतृत्वं भारतीयाध्यात्मिकगुरुः श्री श्री रविशङ्करः कुर्यात्। तत्रैव नवदिल्लीस्थिते इंडिया गेट एम्फी थिएटर इत्यत्र अपि मध्याह्ने ध्यानसङ्गीतसत्रस्य आयोजनं भवेत्। तावत् गतरात्रौ 8 वादने वैश्विकध्यानसत्रस्य सजीवप्रसारणं करिष्यते। एतस्यां ध्यानायोजनशृङ्खलायां ग्रेटर नोएडा इत्यत्र सूरजपुरस्थले स्थिते केन्द्रीयारक्षिबलपरिसरे अपि विशेषध्यानसत्रस्य आयोजनं समाचरितं गतम्। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।